Now I'm going to breathe that whole bioenergy of Ishwaratva into this Aushadha basically, and then this will be added into a large quantity to reach all of you. So sit. It's a time to sit in the Aushadha process. सर्वपापविनाशनम् नित्यानन्दम् ईश्वरम् सर्वपापविनाशनम् रत्नसानुशरणम्
शैलराजसखं भगाक्षकरं भुजङ्गविभूषणं शैलराजसुतापरिष्कृतचारुवामकलेबरं यक्षराजसखं भगाक्षकरं भुजङ्गविभूषणं शैलराजसुतापरिष्कृतचारुवामकलेबरं क्ष्वेलनीलगलं परश्वधधारिणं मृगधारिणं क्ष्वेलनीलगलं परश्वधधारिणं मृगधारिणं नित्यानन्दम् आश्रये मम किं करिष्यति वै यमः नित्यानन्दम् आश्रये मम किं करिष्यति वै यमः नित्यानन्दम् ईश्वरं सर्वपापविनाशनं नित्यानन्दम् ईश्वरं सर्वपापविनाशनम् कुण्डलीकृतकुण्डलेश्वरकुण्डलं वृषवाहनं
नित्यानन्दम् ईश्वरम् सर्वपापविनाशनम् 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 नित्यानन्दकरि वराभयकरि सौन्दर्यरत्नाकरि निर्धूताखिल घोरपापनिकरि प्रत्यक्ष माहेश्वरी नित्यानन्दकरि वराभयकरि सौन्दर्यरत्नाकरि निर्धूताखिल घोरपापनिकरि प्रत्यक्ष माहेश्वरी राळेयाचलवंश पावनकरि काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरि माता श्री नित्येश्वरी राळेयाचलवंश पावनकरि काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरि माता श्री नित्येश्वरी कारणि पूरणि तारणि रञ्जनि आनन्दिनि कारणि पूरणि तारणि रञ्जनि आनन्दिनि माता श्री नित्येश्वरी कारणि पूरणि तारणि रञ्जनि आनन्दिनि कारणि पूरणि तारणि रञ्जनि आनन्दिनि माता श्री नित्येश्वरी नानारत्नविचित्रभूषणकरी हेमाम्बराडम्बरी नानारत्नविचित्रभूषणकरी हेमाम्बराडम्बरी मुक्ताहारविलम्बमानविलसत्वक्षोजकुम्भान्तरी मुक्ताहारविलम्बमानविलसत्वक्षोजकुम्भान्तरी काश्मीरा गुरुवासिता रुचिकरी